नमस्ते गणपतये नमः। एकदन्तं चतुर्हस्तं बिभ्राणां पाशाङ्कुशं विघ्नविनाशिने शिवसुताय वरदमूर्तये श्री विघ्नेश्वराय नमस्ते नमस्ते तव सुप्रभातम्। ॐ नमस्ते वक्रतुण्डाय मूषिकध्वजाय लम्बोदरं शूर्पसुकर्णं नमो व्रातपतये नमो प्रमदपतये श्री विघ्नेश्वराय नमस्ते नमस्ते तव सुप्रभातम्। ॐ नमस्ते अन्नमय प्राणमय मनोमय विज्ञानमयानन्द श्री विघ्नेश्वराय नमस्ते नमस्ते तव सुप्रभातम्। ॐ नमस्ते श्री महागणाधिपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। नमस्ते नमस्ते श्री विघ्नेश्वराय तव सुप्रभातम्। ॐ नमस्ते ब्रह्ममात्राय प्रबोधितं योगिनो यात्पदं यान्ति तत्कैवल्यम् पदं भजे। नमस्ते नमस्ते श्री विघ्नेश्वराय तव सुप्रभातम्। ॐ नमस्ते रक्तं लम्बोदरं शूर्पसुकर्णं रक्तावपासं रक्तगन्धानुविस्ताङ्गं रक्तपुष्पे सुपूजितं नमो गणपतये विघ्नविनाशिने। नमस्ते नमस्ते श्री विघ्नेश्वराय तव सुप्रभातम्। ॐ नमस्ते ब्रह्ममेधाय मधुमेधाय ब्रह्ममधुमेधाय आध्यानो देव सविता प्रजावात्सविशोभगं विश्वानि देव सवितार्धुरितानि। नमस्ते नमस्ते श्री विघ्नेश्वराय तव सुप्रभातम्। ॐ नमस्ते वागीशाद्य सुमनसा सर्वार्थानमुपक्रमेयं नत्वा कृतकृतास्व तं नमामि गजाननम्। नमस्ते नमस्ते श्री विघ्नेश्वराय तव सुप्रभातम्। ॐ नमस्ते एकदन्ताय महाकाय महाभारत व्रातपतये श्री विनायक प्रमदपतये योगी योगिनां शिवसुताय वरदमूर्तये नमो नमः। श्री विघ्नेश्वराय तव सुप्रभातम्। गणेशकवचं येषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमा। दैत्यानानाविधा दुष्टा साधुदेवद्रुमक्कला अतोऽस्य कण्ठे किञ्चित्यं रक्षां सम्बद्धुमर्णसि ध्यायेत् सिंहगतं विनायकममुं दिर्बाहुमध्ये युगे त्रात्रायां तु मयूरवाहनममुं षड्बाहुकं सिद्धम् ईद्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्येतु द्विभुजं सिताङ्गरुचिरं सर्वार्धरं सर्वदा।
मुकां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने बालचन्द्रस्तु गजास्य श्रोष्ठपल्लवौ जिह्वां पातु गजक्रीडश्चुबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पासपाणिस्तु नासिकां चिन्तितार्ददः गणेशस्तु मुखं पातु कण्ठं पातु गणाधिपः स्कन्दौ पातु गजस्कन्दः स्तने विघ्नविनाशनः हृदयं गणनादस्तु हेरम्बो जठरं महान् धराधरः पातु पार्ष्णौ पृष्ठं विघ्नहरस्मुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गजक्रीडो जानुजङ्गो ऊरु मङ्गलकीर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्पौ सदावतु क्षिप्रप्रसादनो बाहुपाणि आसप्रपूरकः अङ्गुलीच्च नखान् पातु पद्महस्तोरिनासनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं धूमकेतु सदावतु आमोदस्तग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धि स आज्ञेयां सिद्धिदायकम् दक्षिणस्यामुमाप्लुतो नैव्युतां तु गणेश्वरः प्रतीच्यां विघ्नहर्ता व्याध्याययां गजकर्णकः कौबेर्यां निधिपः पायादीशान्याविसनन्दनः दिवा व्यादेकदन्तस्तु रात्रौ सन्ध्यासु यः विघ्नहृत् राक्षसासुरबेतालग्रह भूतपिशाचतः पाशाङ्कुशधरः पातु रजस्तत्त्वमसुत्रुति ज्ञानं धर्मं च लक्ष्मी च लज्जां कीर्तिं तदाकुलम् इव पूर्धनं च धान्यं च गृहं दारासु तान्नकीन् सर्वायुधधरः प्रातौन्मयूरेशो वतात् सदा कपिलो जानुकं पातु गजास्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्ध्रुवम् मरणोच्चाटनार्कर्षस्तम्भमोहनकर्मिणी सप्तवारं जपेदेत्तनानामेकविंशतिः ततत्फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावदिनानि यः कारागृहगतं सद्यो राज्ञा व्यजं च मोचयोत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वंशं नीत्वा प्रकृतिर्च सम्भाञ्जयेत् इदं गणेशकवचं कश्यपेन सविरितम् मुद्गलाय च तेनादमाण्डव्याय महर्षये
मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देहं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाध्या स भवेद्व्याचेत् राक्षसासुरबेतालदैत्यदानवसम्भवाः। इति श्रीगणेशपुराणे श्रीगणेशकवचं सम्पूर्णम्। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशितेव दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न ते तरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वनं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरगणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशितेव दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न ते तरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वनं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम्। महागणेश पञ्चरत्नमाधरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरगणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्।
गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम् इववक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम् सुमुखाय सुसङ्घाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानन्त तारणायास्तु मङ्गलम् वक्रतुण्डाय वठवे वन्दाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्णपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशितेव दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम् न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतं नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोत्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वनं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम् महागणेश पञ्चरत्नमाधरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरगणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात् गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम् इववक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम् सुमुखाय सुसङ्घाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानन्त तारणायास्तु मङ्गलम् वक्रतुण्डाय वठवे वन्दाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्णपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय
विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशितेव दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम् न तेतरातिभीकरं नवोदितार्कभास्वरं समत्सुरारिनिर्झरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वनं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततिम् महागणेश पञ्चरत्नमाधरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरगणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात् गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनादाय नायकायास्तु मङ्गलम् इव वक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानन्त तारणायास्तु मङ्गलम् वक्रतुण्डाय वठवे वन्दाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये महागणपतिं मनसा स्मरामि महागणपतिं मनसा स्मरामि वसिष्ठवामदेवादिवन्दितमहागणपतिं महादेवसुतम् महादेवसुतं गुरुगुहनुतं महादेवसुतं गुरुगुहनुतं मानकोटि प्रकाशं शान्तं महाकाव्यनाटकादिप्रियं मूषिकवाहनमोदकप्रियं महागणपतिं मनसा स्मरामि
महागणपतिं मनसा स्मरामि वसिष्ठवामदेवादिवन्दितमहागणपतिं मनसा स्मरामि। महागणपतिं मनसा स्मरामि महागणपतिं मनसा स्मरामि वसिष्ठवामदेवादिवन्दितमहागणपतिं महादेवसुतं महादेवसुतं गुरुगुहानुतं महादेवसुतं गुरुगुहानुतं मारकोटि प्रकाशं शान्तं महाकाव्यनाटकादिप्रियं मूषिकवाहनमोदकप्रियं महागणपतिं मनसा स्मरामि महागणपतिं मनसा स्मरामि वसिष्ठवामदेवादिवन्दितमहागणपतिं मनसा स्मरामि। महागणपतिं मनसा स्मरामि महागणपतिं मनसा स्मरामि वसिष्ठवामदेवादिवन्दितमहागणपतिं महादेवसुतं महादेवसुतं गुरुगुहानुतं महादेवसुतं गुरुगुहानुतं मारकोटि प्रकाशं शान्तं महाकाव्यनाटकादिप्रियं मूषिकवाहनमोदकप्रियं महागणपतिं मनसा स्मरामि महागणपतिं मनसा स्मरामि वसिष्ठवामदेवादिवन्दितमहागणपतिं मनसा स्मरामि। महागणपतिं मनसा स्मरामि महागणपतिं मनसा स्मरामि वसिष्ठवामदेवादिवन्दितमहागणपतिं महादेवसुतं महादेवसुतं गुरुगुहानुतं महादेवसुतं गुरुगुहानुतं मारकोटि प्रकाशं शान्तं महाकाव्यनाटकादिप्रियं मूषिकवाहनमोदकप्रियं महागणपतिं मनसा स्मरामि महागणपतिं मनसा स्मरामि वसिष्ठवामदेवादिवन्दितमहागणपतिं मनसा स्मरामि।
गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम् इव वक्त्राय चन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्ध विलसन्मस्तकाय च चरणावनतानन्त तारणायास्तु मङ्गलम् वक्रतुण्डाय वठवे वन्दाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्णपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनादाय मङ्गलं हरनूनवे मङ्गलं विघ्नराजाय विघ्नहर्तेस्तु मङ्गलम् श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदयार्धरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। महागणपतिं मनसा स्मरामि महागणपतिं मनसा स्मरामि वसिष्ठवामदेवादिवन्दितमहागणपतिं महादेवसुतं महादेवसुतं गुरुगुहानुतं महादेवसुतं गुरुगुहानुतं मानकोटि प्रकाशं शान्तं महाकाव्यनाटकादिप्रियं मूषिकवाहनमोदकप्रियं महागणपतिं मनसा स्मरामि महागणपतिं मनसा स्मरामि वसिष्ठवामदेवादिवन्दितमहागणपतिं मनसा स्मरामि महागणपतिं मनसा स्मरामि महागणपतिं मनसा स्मरामि वसिष्ठवामदेवादिवन्दितमहागणपतिं महादेवसुतं महादेवसुतं गुरुगुहानुतं महादेवसुतं गुरुगुहानुतं मानकोटि प्रकाशं शान्तं महाकाव्यनाटकादिप्रियं मूषिकवाहनमोदकप्रियं महागणपतिं मनसा स्मरामि महागणपतिं मनसा स्मरामि वसिष्ठवामदेवादिवन्दितमहागणपतिं मनसा स्मरामि महागणपतिं मनसा स्मरामि महागणपतिं मनसा स्मरामि वसिष्ठवामदेवादिवन्दितमहागणपतिं
महादेवसुतम् महादेवसुतं गुरुगुहानुतं महादेवसुतं गुरुगुहानुतं मारकोटि प्रकाशं शान्तं महाकाव्यनाटकादिप्रियम् महाकाव्यनाटकादिप्रियं मूषिकवाहनमोदकप्रियं महागणपतिं मनसा स्मरामि महागणपतिं मनसा स्मरामि वसिष्ठवामदेवादिवन्दितमहागणपतिं मनसा स्मरामि महागणपतिं महागणपतिं मनसा स्मरामि महागणपतिं मनसा स्मरामि वसिष्ठवामदेवादिवन्दितमहागणपतिं महादेवसुतम् महादेवसुतं गुरुगुहानुतं महादेवसुतं गुरुगुहानुतं मारकोटि प्रकाशं शान्तं महाकाव्यनाटकादिप्रियम् महाकाव्यनाटकादिप्रियं मूषिकवाहनमोदकप्रियं महागणपतिं मनसा स्मरामि महागणपतिं मनसा स्मरामि वसिष्ठवामदेवादिवन्दितमहागणपतिं मनसा स्मरामि गणेशकवचं येषोति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमा दैत्या नानाविधा दुष्टा साधुदेवद्रुमक्कला अतोऽस्य कंठे किञ्चित्यं रक्षां सम्बद्धुमर्णसि ध्यायेत् सिंहगतं विनायकममुं दिर्बाहुमध्ये युगे त्रात्रायां तु मयूरवाहनममुं षड्बाहुकं सिद्धम् ईद्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्धरं सर्वदा विनायकस्मिकां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने बालचन्द्रस्तु गजास्य स्रोष्टपल्लवौ
जिह्वां पातु गजक्रीडश्चुबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पासपाणिस्तु नासिकां चिन्तितार्ददः गणेशस्तु मुखं पातु कण्ठं पातु गणाधिपः स्कन्दौ पातु गजस्कन्दहस्तने विघ्नविनाशनः हृदयं गणनादस्तु हेरम्बो जठरं महान् धराधरः पातु पार्ष्णौ पृष्ठं विघ्नहरस्मुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गजक्रीडो जानुजङ्गो ऊरु मङ्गलकीर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्पौ सदावतु क्षिप्रप्रसादनो बाहुपाणि आसप्रपूरकः अङ्गुलीच्च नखान् पातु पद्महस्तोरिनासनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं धूमकेतु सदावतु आमोदस्तग्रतः पातु प्रमोदः पृष्ठक्तोऽवतु प्राच्यां रक्षतु बुद्धि स आज्ञेयां सिद्धिदायकम् दक्षिणस्यामुमाप्लुतो नैव्युतां तु गणेश्वरः प्रतीच्यां विघ्नहर्ता व्याध्याययां गजकर्णकः कौबेर्यां निधिपः पायादीशान्याविसनन्दनः दिवा व्यादेकदन्तस्तु रात्रौ सन्ध्यासु यः विघ्नहृत् राक्षसासुरबेतालग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजस्तत्त्वमसुत्रुति ज्ञानं धर्मं च लक्ष्मी च लज्जां कीर्तिं तदाकुलम् इव पूर्धनं च धान्यं च गृहं दारासु तान्नकीन् सर्वायुधधरः प्रातौन्मयूरेशो वतात् सदा कपिलो जानुकं पातु गजास्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्ध्रुवं मरणोच्चाटनार्कषस्तम्भमोहनकर्मिणी सप्तवारं जपेदेत्तनानामेकविंशतिः ततत्फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावदिनानि यः कारागृहगतं सद्यो राज्ञा व्यजं च मोचयोत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वंशं नीत्वा प्रकृतिर्च सम्भाजयेत् इदं गणेशकवचं कश्यपेन सविरितम् मुद्गलाय च तेनादमाण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देहं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाध्या स भवेद्व्याचेत् राक्षसासुरबेतालदैत्यदानवसम्भवाः इति श्री गणेशपुराणे श्री गणेशकवचं सम्पूर्णम्।